अस्मद्गुरुपरम्परायै नमो नमः। यो नित्यमच्युतपदाम्बुजयुग्मरुक्मव्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोः भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। श्रीमद्वेदान्तदीपे प्रथमाध्यायस्य चतुर्थपादस्य अन्तिमं सप्तमम् अधिकरणं प्रकृत्यधिकरणम्। श्रियः कान्तोऽनन्तो वरगुणगणैकास्पदवपुः हताशेषावद्यः परमखपदो वाङ्मनसयोः अभूमिर्भूमिर्यो नतजनदुषामादिपुरुषो मनस्तत्पादाब्जे परिचरणसक्तं भवतु मे। प्रणम्य शिरसाचार्यंस्तदादिष्टेन वर्त्मना ब्रह्मसूत्रपदान्तस्थवेदान्तार्थः प्रकाश्यते। प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् अभिध्योपदेशाच्च साक्षाच्चोभयाम्नानात् आत्मकृतेः परिणामात् योनिश्च हि गीयते इति षट्सूत्रात्मकम् इदमधिकरणम्। अस्य अधिकरणस्य पारायणम्। परं ब्रह्म किं जगतो निमित्तकारणमात्रम् उत उपादानकारणमपीति संशयः। निमित्तकारणमिति पूर्वः पक्षः। मृत्कुलालादौ निमित्तोपादानयोर्भेददर्शनात् अस्मान्मायी सृजते विश्वमेतत् इत्यादिभिः भेदप्रतिपादनात् ब्रह्मणः अविकारत्वश्रुतिविरोधाच्च राद्धान्तस्तु येनाश्रुतं श्रुतम् इति ब्रह्मविज्ञानेन सर्वविज्ञानप्रतिज्ञानान् प्रतिज्ञानान्यथानुपपत्या प्रतिज्ञान्यथानुपपत्या यथा सौम्यैकेन मृत्पिण्डेन सर्वं मृण्मयम् इति मृत्तत्कार्यदृष्टान्तेन तदुपादानाच्च जगदुपादानकारणमपि ब्रह्मैवेति विज्ञायते। प्रमाणान्तरावसितसकलवस्तुविलक्षणस्य शास्त्रैकसमधिगम्यस्य परस्य ब्रह्मणः सर्वज्ञस्य सर्वशक्तेः कार्यकारणोभयावस्थायामपि स्वशरीरभूतचिरचित्प्रकारतया अवस्थितस्य एकस्यैव निमित्तत्वमुपादानत्वञ्च विरुद्धम्। शरीरभूताचिद्वस्तुगतो विकार इति कार्यावस्थावस्थितस्यापि शरीरिणः परमात्मनः अविकारित्वं सिद्धमेव। चिदचिद्वस्तुशरीरस्य ब्रह्मणः एव उपादानत्वेऽपि ब्रह्मणि अपुरुषार्थविकारास्पर्शप्रदर्शनाय हि अस्मान्मायी सृजते विश्वमेतत्तस्मिंश्चान्यो मायया सन्निरुद्धः इति व्यपदेशः। प्रतिज्ञादृष्टान्तानुपरोधात् उपादानञ्च ब्रह्मैवेति सूत्रार्थः। अभिध्योपदेशाच्च सोकामयता बहुस्यां तदैक्षत बहुस्यां प्रजायेया इति स्रष्टुः ब्रह्मणः स्वस्यैव जगदाकारेण बहुभवनचिन्तनोपदेशाच्च जगदुपादानं निमित्तञ्च ब्रह्मैवेति निश्चीयते। साक्षाच्चोभयाम्नानात् किं स्विद्वनं स वृक्ष आसीत् इत्यादिना जगदुपादाननिमित्तादौ पृष्टे
ब्रह्मवनं ब्रह्म स वृक्ष आसीत् ब्रह्माध्यतिष्ठत् इति उपादानं निमित्तं च उभयं ब्रह्मैवेति साक्षादाम्नायते अतश्च उभयं ब्रह्म आत्मकृतेः तदात्मानं स्वयमकुरुता इति स्रष्टुः आत्मनः एव जगदाकारेण कृतिः उपदिश्यते अतश्च उभयं ब्रह्मैव नामरूपभावाभावाभ्याम् एकस्य कर्मकर्तृभावो न विरुद्धः यदि आत्मानमेव ब्रह्म जगदाकारं करोति तर्हि ब्रह्मणः अपहतपाप्मत्वादिकम् अनवधिकातिशयानन्दस्वरूपत्वं सर्वज्ञत्वम् इत्यादि सर्वं विरुध्यते अज्ञत्वासुखित्वकर्मपश्यत्वादि विपरीतरूपत्वाज्जगतः इत्यत उत्तरं पठति परिणामात् अज्ञब्रह्मविवर्तवादे हि तद्भवत्येव अज्ञानस्य तत्कार्यरूपानन्तापुरुषार्थस्य च वेदान्तयज्ञवेदान्तजन्यज्ञाननिवर्त्यस्य ब्रह्मण्येव अन्वयात् तदा शास्त्रस्य भ्रान्तजल्पितत्वापाताच्च अविभक्तनामरूपसूक्ष्मचिरचिद्वस्तुशरीरकस्य ब्रह्मणो विभक्तनामरूपस्थूलचिरचिद्वस्तुशरीरत्वेन परिणामो हि वेदान्तेषु उपदिश्यते तद्धेदन्तर्हि अव्याकृतमासीत् तन्नामरूपाभ्यां व्याक्रियता इत्येवमादिभिः अपुरुषार्थाश्च विकाराः शरीरभूतचिरचिद्वस्तुगताः कारणावस्थायां कार्यावस्थायां च आत्मभूतं ब्रह्म अपहतपाप्मत्वादिगुणकमेव स्थूलसूक्ष्मावस्थस्य कृत्स्नस्य चिरचिद्वस्तुनः ब्रह्मशरीरत्वं ब्रह्मणश्च तदात्मत्वं यः पृथिव्यां तिष्ठन् यस्य पृथिवीशरीरम् इत्यारभ्य यस्याव्यक्तं शरीरं यस्य अक्षरं शरीरं यस्य मृत्युशरीरम् एष सर्वभूतान्तरात्मापहतपाप्मा दिव्यो देव एको नारायणः इत्येवमादिश्रुतिशतसमधिगतम् अतः सर्वमनवद्यं योनिश्च हि गीयते यद्भूतयोनिं परिपश्यन्ति धीराः कर्तारमीशं पुरुषं ब्रह्मयोनिम् इत्यादिषु सर्वस्य भूतजातस्य परमपुरुषो योनित्वेन गीयते हि शब्दो हेतौ यस्माद्योनिः इति गीयते तस्माच्च उपादानमपि ब्रह्म योनिशब्दश्च उपादानकारणपर्यायः इति प्रकृत्यधिकरणम् एतस्मिन् प्रकृत्यधिकरणे भगवतो नारायणस्य ईश्वरस्य परमपुरुषस्य जगन्निमित्तोपादानत्वम् अभिन्ननिमित्तोपादानत्वम् उपपादयति। लोके तु निमित्तकारणं भिन्नमिव भाति उपादानकारणम् अन्यदिव भाति। तदेव हि नैयायिकाः शास्त्रानुगुणमपि उपपादयन्ति। घटपटादिकार्यं तत्र
घटे कपालद्वयम् उपादानकारणं भवति, मृत्तिका वा उपादानकारणं भवति। पटरूपकार्ये तन्तुः उपादानकारणं भवति, नाम समवायिकारणं भवति इत्यर्थः। निमित्तकारणं कः इति पृष्टे घटे निमित्तकारणं कुलालः, पटे निमित्तकारणं कुविन्दः। कुविन्दनिमित्तक तन्तु उपादानकं कार्यं पटः, कुलालनिमित्तक मृदुपादानकं कार्यं घटः। निमित्तकारणं च कर्ता सः चेतनः, उपादानकारणं तु अचेतनं, तदवयवरूपमेव भवति। यथा पटे तन्तवः अचेतनं निमित्तकारणं, घटे मृत्तिका अचेतनरूपा एव निमित्तकारणं भवति। एवं पुस्तकादिषु पत्रादिकं निमित्तकारणं, नाम तत्तदवयवाः इत्यर्थः। इदं पाञ्चभौतिकं शरीरं नैयायिकानां दृष्ट्या तु पार्थिवं शरीरम्। एतत् शरीरस्य अवयवाः एव शरीरस्य उपादानकारणं भवति। निमित्तकारणं तु चेतनः एव, पिता वा माता पितरौ अथवा ईश्वराधिष्ठितपिता कारणं भवति। नाम चेतनः एव निमित्तकारणं भवति, न तु अचेतनः। लोकेपि एवमेव प्रथा परिदृश्यमाना भवति, युक्तियुक्तरूपेण भाति। अतः निमित्तकारणम् एवञ्च उपादानकारणम् उभयमपि भिन्नमेव भवति। अतः ब्रह्मणः परमपुरुषस्य जगन्निमित्तत्वम् उपादानत्वम् उभयमपि कथमपि न सम्भवितुमर्हति इति पूर्वपक्षिणाम् आशयः। अतः जगतः ब्रह्म किम् उपादानकारणम् उत निमित्तकारणम् इति पृष्टे निमित्तकारणत्वमेव उपपादनीयम्, उपादानकारणं तु जगदवयवरूपेण विद्यमानाः तत्तत्कार्यस्य तत्तदवयवाः एव उपादानकारणम् इत्येवं रूपेण उपपादनीयमापतति। अतः स्पष्टयति, तत्र सन्देहोऽपि जायते। परं ब्रह्म किं जगतः निमित्तकारणम् उत उपादानकारणमपि। निमित्तकारणविषये तु सन्देहो नास्ति, तेऽपि अङ्गीकुर्वन्ति। उपादानकारणं भिन्नम् इत्यत्रैव विप्रतिपत्तिः। अतः सिद्धान्तिनाम् अभिप्रायेण यथा ब्रह्म निमित्तकारणं तथा उपादानकारणमपि। अतः निमित्तकारणमेव इति पूर्वः पक्षः, उपादानकारणमपि इति सिद्धान्तः। निमित्तकारणमेव इति ये परं पूर्वपक्षिणः नैयायिकादयः वदन्ति, तेषां दृष्ट्या तु मृत्कुलालादौ उपादानयोः भेददर्शनात्। निमित्त उपादानयोः भेददर्शनात्। कुत्र? मृत्कुलालादौ। मृत्तिका उपादानकारणं, कुलालः निमित्तकारणम्। अनयोर्मध्ये चेतनाचेतनरूपः भेदः स्पष्टरूपेण परिदृश्यमानः एव भवति।
अतः निमित्तकारणम् उपादानकारणात् भिन्नमेव भवेत्। निमित्तकारणम् उपादानकारणमपि इति तु वक्तुमेव न शक्यते इति तात्पर्यम्। तदाधारेणैव श्रुतिवाक्यमपि अस्मान् मायी सृजते विश्वमेतत् इत्यस्ति। अस्मात् मूलप्रकृतेः परस्तादेव मायी माया अस्मिन् अस्ति इति मायी कः भगवान्। माया विशिष्टः अयं पुरुषः अनेनैव सृष्टिं करोति, मायाम् उपादायैव सृष्टिं करोति, प्रकृतिम् उपादायैव सृष्टिं करोति। चेतनः अयं सर्वकर्ता, परन्तु प्रकृतिम् उपादाय मूल प्रकृतिम् उपादाय भूतसूक्ष्मरूपेण विद्यमानाम् इमां प्रकृतिम् उपादाय एव मायी विश्वमेतत् सृजति। एवञ्च प्रकृतिः माया पुरुषः इति चेत् सः स्वयं मायी पुरुषः, माया अचेतनं, मायी मायाम् उपादाय सृष्टिं करोति। अस्मान् मायी सृजते, अस्मादेव सृजते, प्रधानादेव सृजते। कः? मायी माया विशिष्टः सः कः? परमात्मा इति मायिनं परमात्मानं मायापेक्षया प्रकृतेः अपेक्षया भिन्नरूपेण उपादाय उपपाद्य निमित्तकारणं तं मायिनं परमपुरुषं वक्ति उपादानकारणरूपेण प्रधानम् उपपादयति। श्रुतिरपि एतदेव खलु वक्ति। अतः उपादानकारणनिमित्तकारणयोः भेदः यथा लोके दृश्यते, यथा वा नैयायिकाः उपपादयन्ति, यथा वा अन्येऽपि तान्त्रिकाः उपपादयन्ति, योगिनः अपि योगशास्त्राधिकारिणः अपि उपपादयन्ति, तद्वदेव श्रुतौ अपि मायिनं तं परमपुरुषं परमात्मानं निमित्तकारणम् उपादानकारणात् प्रधानात् भिन्नरूपेणैव उपपादनात् स्पष्टरूपेण इदं परं ब्रह्म जगन्निमित्तकारणमेव न उपादानकारणं भवितुमर्हति इति। अस्मत् शब्देन प्रकृतिः सूचिता वा जीवः? प्रधानम् अस्मात्, अस्मादिति हेतौ पञ्चमी भेदप्रतिपादनात् ब्रह्मणः एवं रूपेण उपपादनात् अस्मात् सृजते। न केवलं तावदेव, यदि प्रकृतिः अपि स्वयमेव तदानीं स्वयं एवं रूपेण प्रपञ्चरूपेण परिवर्तितो भवति। यथा घटः तत्र मृत्तिका घटरूपेण भवति इति चेत् विकारं प्राप्नोति। यदि निमित्तकारणवत् उपादानकारणमपि परं ब्रह्मैव, तदानीं परं ब्रह्म जगद्रूपेण परिणमते इति चेत् परं ब्रह्मणि विकारः आयाति। तत्तु परं ब्रह्म निर्विकारं निरञ्जनम् इत्युपपाद्यते। अतः निर्विकारत्वश्रुतिः या वर्तते तच्छ्रुतिविरोधोऽपि भवति। अतः स्पष्टयति निर्विकारश्रुति अविकारत्वश्रुतिरस्ति खलु, तादृशश्रुतिविरोधाच्च अत्र सर्वत्रापि उपादानकारणं मिथ्याकारकं भिन्नमेव, तस्मात् मायी श्रूयते। इदानीं तु उपादानकारणं भिन्नं चेत् परमपुरुषापेक्षया तस्यैव विकारः, परमपुरुषस्य विकारो नास्ति, निमित्तकारणरूपेण विद्यमानः सः निर्विकारी एव। अतः
श्रुतिविरोधप्रसक्तिरपि न भवति इत्येवं रूपेण दर्शनात् तत्तादृशे प्रबले पूर्वपक्षे प्राप्ते राद्धान्तस्तु प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् येनाश्रुतं श्रुतं भवति इति ये ब्रह्मविज्ञानेन सर्वविज्ञानप्रतिज्ञान अन्यथा अनुपपत्या यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं भवति इति मृत् तत् कार्यदृष्टान्तेन तदुपादानाच्च जगदुपादानकारणमपि ब्रह्मैव इति विज्ञायते। एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा अस्ति। एकं ज्ञातं चेत् सर्वं ज्ञातं भवेत्, कार्यं ज्ञातं चेत् कारणं ज्ञातं भवति। दृष्टान्तमपि दर्शयति। मृद् अवगता चेत् मृण्मयं सर्वमपि अवगतं भवति। तन्तुः अवगता चेत् तन्तुना उत्पन्नाः पदार्थाः सर्वेपि अवगताः भवन्त्येव। अतः वदति यथा सौम्य एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं भवति। मृदयं घटः, मृदा समुत्पन्नो घटः, मृदा समुत्पन्ना भित्तिः, मृदा समुत्पन्नः पात्रविशेषः, एवमेव खलु वक्तव्यम्। तदानीम् एकस्य ज्ञानेन सर्वं विज्ञातं भवति, कारणस्य ज्ञानेन कार्यं सर्वमपि निखिलं विज्ञातं भवति। प्रश्नः अपि एतादृशः एव। येन श्रुतं श्रुतं भवति, अमतं मतं भवति, विज्ञातं अविज्ञातं विज्ञातं भवति। तत् किम्? तत् परं ब्रह्म। तद् ज्ञातं चेत् सर्वं ज्ञातं, तत् श्रुतं चेत् सर्वं श्रुतं, तद् विज्ञातं चेत् सर्वं विज्ञातं। कारणं विज्ञातं चेत् कार्यं विज्ञातं। मृदवगतं चेत् मृद्विकारादिकं निखिलमपि अवगतं। तन्तुः अवगता चेत् तन्तुविकारेण उत्पन्नाः सर्वेपि पटाः विभिन्नाः विभिन्नजातीयाः अपि अवगताः एव भवन्ति। अतः कारणविज्ञानेन कार्यविज्ञानं यथा इति दृष्टान्तपुरस्सरम् उपपादयति श्रुतिः। एकेन मृत्पिण्डेन सर्वं मृण्मयं विज्ञातं भवति इति मृत्कार्यदृष्टान्तेन मृदः कार्यात्मकघटस्य उपादानत्वं साधयति। तदुपादानाच्च जगदुपादानकारणमपि ब्रह्मैव। जगदित्याकारकं परमपुरुषस्य परस्तादेव समुत्पन्नं। परमपुरुषस्य विकारः एव। सः स्वयं वदति अहमेव बहु भवेयम् इति। अतः तदुपादानाच्च जगदुपादानकारणमपि ब्रह्मैवेति निश्चीयते। प्रमाणान्तरावसितसकलवस्तुविलक्षणस्य शास्त्रैकसमधिगम्यस्य परस्य ब्रह्मणः सर्वज्ञस्य सर्वशक्तेः उपादानत्वम् एकस्यैव अविरुद्धम्। इदं परं ब्रह्म ईश्वरः परमपुरुषः शास्त्रैकसमधिगम्यः। अन्यत् किमपि तत्र प्रमाणमेव न भवति। एतदानुगुण्येनैव अन्यस्य प्रामाण्यम्। शास्त्रेण एकेनैव समधिगम्यः अयम् ईश्वरः परमपुरुषः परमात्मा परं ब्रह्म। सः सर्वज्ञः सर्वशक्तः अघटितघटनासमर्थः। सः स्वयमेव निमित्तकारणमपि भवितुमर्हति उपादानकारणमपि भवितुमर्हति। तत्तादृशस्य सामर्थ्यविशेषस्य तस्मिन् विद्यमानत्वात् सः परमपुरुषः समृद्धग्रन्थिः अनूनः आप्तः वशी
स्पष्टयन्ति पश्यन्तु। सर्वज्ञः अयं कार्यकारण उभय अवस्थायामपि अवस्थितः। कथमवस्थितः? कार्यावस्थायामपि स्वशरीरेण सहैव अवस्थितः, कारणावस्थायामपि स्वशरीरेण सहैव अवस्थितः। कारणावस्थायामपि चिदचित् इति उभयमपि तच्छरीरं, कार्यावस्थायामपि चिद् अचित् इत्याकारकं तच्छरीरमेव। कार्यावस्थायां स्थूलं शरीरं, कारणावस्थायां सूक्ष्मं शरीरं, कार्यावस्थायां नाम रूप विभाग अर्ह शरीरं, कारणावस्थायां कारणावस्थायां नाम रूप विभाग अनर्हं शरीरम्। अतः चिदचिद्वस्तु प्रकारतया एव अवस्थितः कारणावस्थायां कार्यावस्थायाम्। तत् कारणावस्थायां कार्यावस्थायामपि एवं भवति। अतः तत्कृते निमित्तत्वमपि सम्भवति, एवं उपादेयत्वम् उपादानत्वमपि सम्भवति। प्रमाणान्तर अवसित सकल वस्तु विलक्षणस्य प्रमाणान्तर अवसित सकल अन्येन केनापि प्रमाणेन अवगन्तुं न शक्यः, केवल शब्दैकसमधिगम्यः। प्रमाणान्तर अवसित सकल वस्तु विलक्षणः, प्रमाणान्तरेण केनापि अवगन्तुं न शक्यः। किञ्च सर्वेभ्यः इतरवस्तुभ्यः सः विलक्षणः, जीवापेक्षया अतिरिक्तः। जीव एव आत्मा नास्ति। जगतीतले विद्यमान सकलवस्तु विलक्षणः प्रमाणान्तर अवसित सकलवस्तु विलक्षणस्य इति। तस्य परमपुरुषस्य परमात्मनः ईश्वरस्य उपादानत्वं निमित्तत्वम् उभयमपि अविरुद्धं तत्र भवितुमर्हति। शरीरभूत चिदचिद्वस्तुगतो विकारः। विकारः भवति खलु, तदेव स्वयं बहु भवति चेत् विकारः अस्ति, विकारो जायते, परन्तु शरीरगतः विकारः। यथा अयं जीवः अग्रेपि पुनः पुनः आकारान्तरं प्राप्नोति, अग्रेपि पुनः जन्मजन्मान्तरं प्राप्नोति, तथापि विकारः एतस्मिन् जीवात्मनि न भवति, अपि तु शरीरे एव भवति, पाञ्चभौतिके देहे। तद्वत् शरीरभूतचिदचिद्वस्तुगतः विकारः। कारणावस्थायामपि चिदचिदस्ति, कार्यावस्थायामपि चिदचिदंशविशिष्टः एव परमात्मा। अतः चिदचिदंशभूते एतस्मिन्नेव भवति दोषः। अतः स्पष्टयति। कुत्रास्ति? शरीरभूतचिदचिद्वस्तुगतो विकारः कार्यावस्थावस्थितस्य शरीरिणः परमात्मनः। कार्यावस्थायां कारणायावस्थायामपि तद्भवति, कार्यावस्थायां प्रपञ्चरूपेण भवति, तथापि तस्मिन् विकारो न भवति, अविकारित्वं सिद्धमेव। तर्हि विकारः कुत्र? विकारः कुत्र इति चेत् शरीरे विकारः, चिदंशे अचिदंशे विकारः, चिदंशे ज्ञानविकारः, अचिदंशे आकारविकारः, भौतिकविकारः अचिदंशे। चिदंशे तो तत्तादृशः एव ज्ञानविकारः भवति, भावविकारः भवति। अतः स्पष्टयति शरीरभूतचिदचिद्वस्तुगतो विकारः शरीरिणि परमात्मनि विकारो न भवति। कार्यावस्थावस्थितस्यापि शरीरिणः परमात्मनः
अविकारित्वं सिद्धमेव कार्यरूपेण प्रपञ्चरूपेण स्वयं बहु भवति परन्तु तस्मिन् नित्यं तन्तु साधितमेव भवति विद्यमानमेव भवति कदापि तन् न अपगच्छति अविकारित्वं सिद्धमेव चिदचिद्वस्तु शरीरस्य ब्रह्मणः एव उपादानत्वम् चिदचिद्वस्तु शरीरस्यैव ब्रह्मणः उपादानत्वं चिद्वस्तु अचिद्वस्तु उभयमपि शरीररूपेणैव उपादाय तत् परं ब्रह्म कारणं भवति कार्यावस्थायां कारणावस्थायामपि अतः अपुरुषार्थविकारास्पर्शप्रदर्शनाय अपुरुषार्थविकारास्पर्शप्रदर्शनाय विकारः यदि ब्रह्मणि आयाति तदानीम् अपुरुषार्थसम्बन्धः आगतः अतः विकार स्पर्शदर्शनाय स्पर्शत्वं विकारस्य स्पर्शो नास्त्येव इति दर्शयितुमेव अतः अविकारित्वं सिद्धमेव परमात्मनि परमात्मनः अविकारित्वं सिद्धं भवति चिदचिद्वस्तु शरीरस्य ब्रह्मणः एव उपादानत्वे ब्रह्मैव उपादानं विशिष्टं ब्रह्म उपादानं चिदचिद्वस्तु विशिष्टं ब्रह्म उपादानं चिदचिद्वस्तु विशिष्टं ब्रह्म कार्यम् इदानीम् अस्मत् शब्देन कः निर्दिष्टः अत्र अस्ति खलु अस्मान् मायि पश्यतु ब्रह्मणि अपुरुषार्थविकार अस्पर्शप्रदर्शनाय अस्मान् मायि सृजते विश्वमेतत् तस्मिंश्च अन्यो मायया सन्निरुद्धः अस्मात् मायि सृजते प्रकृतिम् उपादायैव सृजति अस्मात् सृजति इति चेत् मूलकारणभूता प्रकृतिरेव तमुपादाय सर्जनं करोति अतः विकारः मायायामेव भवति मायी परमात्मा शुद्धः एव भवति तस्मिन् विकारसम्बन्धः एव नायाति अस्मान् मायि सृजते इत्याकारकवाक्ये क्लेशो नास्ति सः स्वशरीरभूतं भूतां मायां प्रकृतिं भूतसूक्ष्मरूपाम् उपादाय एव विस्तारं करोति सृष्टिं करोति प्रपञ्चं सृजते विस्तृतं अण्डकोटिब्रह्माण्डरूपं प्रपञ्चं सृजते विकारस्तु मायायामेव मायी तु अयं साक्षीरूपेण विद्यमानः परमपुरुषः परमात्मा परब्रह्म निर्विकारः एव अवतिष्ठते इति व्यपदेशः प्रतिज्ञादृष्टान्तानुपरोधात् उपादानञ्च ब्रह्मैव एवं प्रतिज्ञा एवञ्च दृष्टान्तः इति अनयोः द्वयोः उपरोधः न भवेत् न उपरोधः अनुपरोधः अनुपरोधात् प्रकृतिः एव उपादानं निमित्तञ्च क्षम्यतां प्रकृतिः इत्याकारकं यद्वर्तते तदुपादाय ब्रह्मैव सृष्टिं करोति एवञ्च प्रकृतिः अपि स्वशरीरमेव स्वयमेव अतः ब्रह्मैव उपादानकारणं ब्रह्मैव निमित्तकारणमपि प्रतिज्ञा दृष्टान्तः इति प्रतिज्ञा एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा दृष्टान्तः यथा सौम्य एकेन मृत्पिण्डेन सर्वं निर्णयं विज्ञातं भवति तादृशदृष्टान्तानुगुणत्वेन रूपेण एकविज्ञानेन सर्वविज्ञानप्रतिज्ञा वक्तव्या तदुभयमपि विरुद्धं न भवेत् यदि उभयम् उपादानं निमित्तम् उभयमपि एकमेव भवति तदानीमेव दृष्टान्तः एवञ्च प्रतिज्ञा एतत् इति उभयमपि
अविरुद्धं भवति। अतः अत्र उपादानत्वम् उपादानकारणत्वं निमित्तकारणत्वम् इति उभयमपि परब्रह्मणि एव परमपुरुषे एव इति साधनीयम्। अभिध्योपदेशाच्च सो कामयता बहुस्यां प्रजायेयेति सतपोतप्यता सतपस्तत्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाध्येव खल्विमान् इत्यादि आयाति। बहुस्यां प्रजायेय इति भवति। सृष्टुः ब्रह्मणः स्वस्यैव जगदाकारेण बहुभवनचिन्तनं स्वयमेव बहु भवति, जगद्रूपेण बहु भवति। भवद्रूपेण मद्रूपेण घटपटादिरूपेण जगतीतले विद्यमान सकलपदार्थरूपेण भवति, बहु भवति, स्वयमेव बहु भवति। बहुभवनचिन्तन उपदेशः अत्र कृतः। अभिध्या अभितः ध्यानं पूर्णरूपेण एकं चिन्तनं तत्र अभिहितं। बहुभवनचिन्तनं स्वस्यैव बहुभवनचिन्तनं स्वस्यैव बहुभवनरूपचिन्तनस्य श्रुतौ स्पष्टरूपेण प्रतिपादनात् जगदुपादानं निमित्तम् उभयमपि ब्रह्मैव भवति इत्यर्थः इति निश्चीयते। साक्षाच्च उभयाम्नानात् श्रुतौ साक्षादेव उपादानकारणत्वं निमित्तकारणत्वम् उभयमपि आम्नातम् समन्तात् उक्तम्। कुत्र उक्तं? किं स्विद्वनं स उस वृक्ष आसीत्। किं स्विद्वनं स उत वृक्ष आसीत्। वनं वर्तते, वने वृक्षं किं स्वित् भवति। तदानीं वदति ब्रह्मवनं ब्रह्म स वृक्ष आसीत्। वनमपि ब्रह्मैव वृक्षः अपि ब्रह्मैव। पश्यन्तु, वनं कार्यं, कारणं तु वृक्षाः। वृक्षाः एव यदि न भवन्ति तर्हि वनं न भवति। वनम् इति कार्यं सिद्धं भवति चेत् तदानीं कारणं वृक्षाः एव भवन्ति। अत्र वनं किं वृक्षः कः इति चेत् वनमपि ब्रह्मैव वृक्षोऽपि ब्रह्मैव, कारणमपि ब्रह्मैव कार्यमपि ब्रह्मैव, तन्तुरपि ब्रह्मैव पटोऽपि ब्रह्मैव, मृदपि ब्रह्मैव घटोऽपि ब्रह्मैव। ब्रह्मवनं ब्रह्म स वृक्ष आसीत् इति न तावदेव वदति। ब्रह्मवनं ब्रह्म स वृक्षः ब्रह्म अध्यतिष्ठत् इति वदति। तत्तादृशं वनं यत् कार्यं वर्तते तस्य अध्यक्षतानिर्वहणं निमित्तकारणत्वनिर्वहणं नियमनादिकम् अधिकारादिकं स्वयं ब्रह्मैव करोति। ब्रह्म अध्यतिष्ठत् इति उपादानं निमित्तम् उभयमपि ब्रह्मैव इति खलु वक्ति। उपादानकारणभूतवृक्षोऽपि ब्रह्मैव, निमित्तकारणभूत यद् निमित्तकारणभूतं भूतः अध्यक्षः स्वयं ब्रह्मैव इति साक्षादपि उच्यते। साक्षादपि उभय आम्नानात् निमित्त उपादान आम्नायात् अनेनापि निश्चेतुं शक्यते परमपुरुषस्य परब्रह्मणः ब्रह्मतत्त्वस्य ईश्वरस्य अक्षरशब्दवाच्यस्य पूर्णपुरुषोत्तमस्यैव जगदुपादानत्वं निमित्तत्वं च नान्यस्य कस्यापि। आत्मकृतेः
तदात्मानम् आत्मा करोति स्वयं तदात्मानं स्वयम् अकुरुत आत्मानमेव स्वयं प्रपंचरूपेण अकुरुत जगद्रूपेण अकुरुत आत्मानमेव अकुरुत स्वामेव बहुभावयति इति स्रष्टुः आत्मनः एव जगदाकारेण कृतिः व्यपदिश्यते अतश्च उभयं ब्रह्मैव जगदुपादानं निमित्तं च ब्रह्मैव कर्म किं कर्ता कः यत्कर्ता नाम रूप विभाग अनर्ह ब्रह्म कार्यं नाम रूप विभाग अर्हं ब्रह्म जगत् अतः स्पष्टयति नाम रूप भावाभावाभ्याम् एकस्यैव कर्मकर्तृभावो न विरुद्धः एकस्यैव कर्म ऑब्जेक्ट जगद्रूपेण अवस्थानं तस्यैव कर्तृभावः अपि नामरूप विभाग अनर्हं ब्रह्म कारणं नामरूप विभाग अर्हं ब्रह्म कार्यम् यदि आत्मानमेव ब्रह्म जगदाकारं करोति तर्हि ब्रह्मणः आत्मनः एव जगदाकारं करोति तर्हि ब्रह्म जगद्रूपेण भवति तर्हि अपहतपाप्मा कथं पाप्मादिकं तत्र भवेदेव खलु पुण्यपापाद्यनुगुणत्वेन रूपेणैव खलु प्रपञ्चे सृष्ट्यादिकं भवति विस्तारादिकं भवति अतः अपहतपाप्मा विजरो विमृत्युर्विशोको विजिगत्सो विपासः सत्यकामः सत्यसङ्कल्पः इत्यादिरूपेण गुणाष्टकवैशिष्ट्यं यत् परमपुरुषस्य वर्तते तत् कुत्र गतं तर्हि जीवस्तु मुक्तावस्थायां गुणाष्टकविशिष्टो भवति एष तु सर्वदा सार्वकालिकरूपेण गुणाष्टकः खलु विजरः विमृत्युः मृत्युर्नास्ति जरा नास्ति कोऽपि दोषः नास्ति पाप्मा नास्त्येव अपहतं पाप्मा यस्मात् सः अपहतपाप्मा समीपमेव नायाति पापम् इत्याकारकम् तत्तादृशः अयम् ईश्वरः तर्हि अपहतपाप्मत्वं न भवति खलु स्वयं बहु भवति चेत् स्वयं प्रपञ्चाकाररूपेण भवति चेत् अतः अनवधिकाधियानन्दस्वरूपं ब्रह्म सर्वज्ञं परं ब्रह्म इत्यादि यत् व्यपदिश्यते तद्विरुद्धं भवति किञ्च अज्ञत्व असुखित्व कर्मवश्यत्वादि विपरीतरूपत्वात् जगतः जगद्यद्वर्तते तत् अज्ञं जगदीतले जीवः अस्ति बद्धरूपेण वर्तते सः अज्ञः प्रपञ्चः एव परं ब्रह्म इति चेत् जगत् परं ब्रह्म कार्यं परं ब्रह्म तर्हि अज्ञः परं ब्रह्म असर्वज्ञः परं ब्रह्म असुखी परं ब्रह्म इति खलु भवति एवं जगतीतले विद्यमानाः सर्वेपि कर्मवश्याः वशीभूताः परमपुरुषस्तु अकर्मवश्यः तर्हि जगद्रूपेण स्वयं बहु भवति इत्येवं रूपेण अङ्गीक्रियते चेत् जगद्गताः ये परं दोषाः वर्तन्ते ते दोषाः अज्ञत्व सुखित्व कर्मवश्यत्वादयः परे ब्रह्मणि आयान्ति खलु इत्येवं रूपेण पुनराशङ्कायां सत्यां भक्ति इत्युत्तरं पठति परिणामात् अज्ञब्रह्मविवर्तवादे हि तद्भवत्येव ब्रह्मविवर्तवादे तद्भवति ब्रह्मैव विवर्तो भवति तदानीं तु तद्भवति दोषादिकं तस्मिन् आयाति
अज्ञानस्य तत्कार्यरूप अनंत अपुरुषार्थस्य वेदांतजन्य ज्ञान निवर्त्यस्य ब्रह्मण्येव अन्वयात्। अज्ञं ब्रह्म, अज्ञं ब्रह्म सर्वज्ञं भवति। ब्रह्मैव स्वीय अज्ञानात् बहु भवति इति खलु ते वदन्ति। स्वीय अज्ञानात् बहु भवति इति यदा उच्यते तदानीम् अज्ञत्वम् आगतम्, अज्ञानम् आगतम्। स्वयं बहु भवति, अतः अज्ञानात् बहु भवति, अतः प्रपञ्चगतदोषाः अपि कार्यरूप अपुरुषार्थाः अपि ब्रह्मण्येव भवन्ति। वेदान्तजन्यज्ञाननिवर्त्यस्य ब्रह्मण्येव। वेदस्य अन्तः वेदान्तः उपनिषत् तज्जन्यज्ञानादेव मोक्षः नाम अज्ञत्वनिवृत्तिः। तदानीं वेदान्तजन्यज्ञाननिवर्त्यत्वं ब्रह्मणि आयाति। ब्रह्म वेदान्तज्ञाननिवर्त्यः ब्रह्म ब्रह्म तस्मिन्नेव ब्रह्मणि एते दोषाः अन्विताः भवन्ति। तदानीं शास्त्रस्य भ्रान्तजल्पितत्वं, शास्त्रं यद्वदति अनवधिकातिशयं ब्रह्म निर्गुणं नाम निर्गुणं ब्रह्म, गुणरहितं ब्रह्म इति, सगुणं ब्रह्म इति, निर्गुणं ब्रह्म इति नास्ति, सगुणं ब्रह्म इत्येवं रूपेण इदमित्थम् एतावदेव गुणः इत्येवं रूपेण नास्ति। अनवधिकातिशय अनन्तकल्याणगुणाकरं ब्रह्म, दोष अस्पृष्टं परं ब्रह्म। तत्सर्वं तु कथमपि न उपपादयितुं शक्यते। अतः तत्सर्वं वाक्यं भ्रान्तिजल्पितमिति स्यात्। अविभक्तनामरूपसूक्ष्मचिदचिद्वस्तुशरीरकस्य ब्रह्मणः विभक्तनामरूपस्थूलचिदचिद्वस्तुशरीरत्वेन परिणामो हि वेदान्तेषु उपदिश्यते। अस्माकं वेदान्ते वेदस्य अन्तभागे उपनिषदि अज्ञब्रह्मविवर्तवादः नोच्यते। परिणामवादः हि उच्यते। कस्य? ब्रह्मणः एव परिणामवादः। कीदृशस्य ब्रह्मणः? चिदचिद्वस्तुशरीरकस्य ब्रह्मणः एव परिणामः। कारणावस्थायामपि चिदचिद्वस्तुशरीरकः, कार्यावस्थायामपि चिदचिद्वस्तुशरीरकः, कारणावस्थायां सूक्ष्मचिदचिद्वस्तुशरीरकः, कार्यावस्थायां जगद्रूपेण यदा परिणतो भवति तदानीं स्थूलचिदचिद्वस्तुशरीरकः परं ब्रह्म, परिशरीरकं परं ब्रह्म, सूक्ष्मचिदचिद्वस्तुशरीरकं परं ब्रह्म कारणावस्थायां। परन्तु तदानीं नाम्ना रूपेण च वक्तुं शक्यं न भवति। नामरूपविभाग अनर्हं तत् सूक्ष्मचिदचिद्वस्तुशरीरं ब्रह्म, नामरूपविभाग अर्हं एतत् कार्यावस्थं सुस्थूलचिदचिद्वस्तुशरीरं परं ब्रह्म। अतः विकारो भवति, विकारः शरीरे भवति, चिदंशे अचिदंशे च। परमपुरुषे परे ब्रह्मणि विकारो नास्ति। तदानीम् अविकारत्वश्रुतिः अपि संरक्षितः भवति। विकारोऽपि भवति, शरीरे भवति, तत्तु दृश्यते अपि। तन्तुना पटः जायते, पटे विकारः वर्तते एव, अचिद्वस्तुनि विकारः अस्ति। एवञ्च चेतनः यदा भवति, चेतने ज्ञानविस्तारः भवति, जीवः। अतः सङ्कोचविकासादिकं तु चिदंशे अचिदंशे भवति, ईश्वरांशे न भवत्येव। अतः ईश्वरस्य तस्य
ನಿರ್ವಿಕಾರತ್ವಂ ಪರಿರಕ್ಷಿತಂ ಭವತಿ. ब्रह्मत्वादज्ञानगतं पुनः एकवारम् अज्ञं परं ब्रह्म स्वयमेव स्वीय अज्ञानेन अविद्यया इति खलु वदन्ति. अविद्या नाम अज्ञानं तेषां दृष्ट्या. स्वीयया अविद्यया एव बहु भवति, जगद्रूपेण भवति. यदा च अज्ञानं निवृत्तं भवति तदानीं बहुत्वम् अपगच्छति, एकज्ञानमायाति, एकं ब्रह्म इति भवति. ब्रह्मैक्यज्ञानम् आगतं चेत् तदानीं तु मोक्षः इति खलु उपपादयन्ति. अतः अज्ञब्रह्मविवर्तवादः सः. अस्माकं तु परिणामवादः, परन्तु एषः परिणामवादः यो वर्तते यत् सूक्ष्मचिदचिद्विशिष्टस्य परब्रह्मणः स्थूलचिदचिद्विशिष्टरूपेण परिणामः. एवञ्च एतादृशपरिणामवादः एव वेदान्ते उपदिश्यते. कुत्र उक्तं? तद्धेदं तर्हि अव्याकृतमासीत्. तद्धि तदानीं सृष्टेः आदौ इदं हि प्रसिद्धौ अव्याकृतं व्याकर्तुं शक्यं नासीत्. न व्याकृतं, व्याकृतं न भवितुमर्हति. शब्देनापि वक्तुं व्याकृतं न भवति, स्वरूपेणापि व्याकृतं न भवति. अतः नाम्ना रूपेण च विभज्य प्रतिपाद्यमानं न भवति. नामरूपविभाग अनर्हं तत्. तद्धि अव्याकृतमासीत्. तन्नामरूपाभ्यां व्याक्रियता. यदा च सृष्टिः तदानीं नाम्ना रूपेण च व्याकरणमभूत्, विस्तारः अभूत्, परिणामः अभवत्. यदा च स्थूलरूपेण भवति तदानीमेव खलु शब्देन व्यवहारः, रूपेण ग्रहणं. स्थूल सूक्ष्म अवस्थस्य कारणावस्थायां कार्यावस्थायां च आत्मभूतं ब्रह्म. कार्यावस्थायामपि ब्रह्म, कारणावस्थायामपि ब्रह्म. तत् आत्मभूतं ब्रह्म. तत्र विकारो नास्ति. यद् तत् पाप्मादिना विसृष्टम्, अतः अपहतपाप्मत्वादिकं तत्र परिरक्षितमेव भवति. अपहतपाप्मत्वादिगुणकमेव तत् परं ब्रह्म. कारणावस्थायां कार्यावस्थायां च स्थूलसूक्ष्मावस्थस्य कृत्स्नस्य चिदचिद्वस्तुनः ब्रह्मशरीरत्वात्. सूक्ष्मावस्थायामपि तत् शरीरमेव, स्थूलावस्थायामपि तत् शरीरमेव भवति. कस्य शरीरं? ब्रह्मशरीरम्. अतः शरीरं विस्तृतमभूत्. ब्रह्मणश्च तदात्मत्वात्. ब्रह्म तु तदात्मा. स्पष्टरूपेण उपपादयति श्रुतिः. पृथिव्यां तिष्ठन् पृथिव्याः अन्तरः, सः अन्तरः अस्ति इति पृथिवी न वेद. यस्य पृथिवी शरीरं स ते आत्मा अन्तर्याम्यमृतः. सः एव ते आत्मा, परमात्मा एव. अक्षरशब्दवाच्यं परं ब्रह्मैव, तवापि आत्मा इति स्पष्टरूपेण. यस्य अव्यक्तं शरीरमित्यपि वदति. अव्यक्तं नाम प्रकृतिः प्रधानं भूतसूक्ष्मं. तदपि शरीरं कस्य? तस्य परमपुरुषस्य. अव्यक्तं शरीरम् इति अव्यक्तं न जानाति. अव्यक्तस्य अन्तः वर्तते परं ब्रह्म, तन्नियमयति इति अव्यक्तं न जानाति, अचेतनं न जानाति. तथापि तस्य नियमनम् अन्तः भूत्वा सः परमपुरुषः परं ब्रह्म करोति. तथापि करोति खलु तत्परं ब्रह्म. तदेव तवापि अन्तर्यामी, अन्तः प्रविष्टः शास्ता. न जानाति इति चेत् किम्? न अवगच्छति. अचेतनम् अहं, मम अन्तः परमपुरुषः अस्ति, सः मम नियमनं करोति इति अहं न जानामि. एतस्य अन्तः अस्ति इति अचेतनमपि न जानाति. अहमपि एतावत्पर्यन्तं न ज्ञातवान्, भवदुपदेशात् अवगतवान्.
वेदान्तादि उपदेशादिना खलु अहमपि अवगतवान्। अन्यथा मत्कृतेपि तद्यादृशं ज्ञानं जीवस्य कृतेपि नास्ति। अतः अचेतनतुल्यम् तथैव वदन्ति अहमपि अचेतनतुल्यः एव आसम्। यथा अचेतनं भगवदन्तर्यामित्वं न जानाति तथा अहमपि भगवदन्तर्यामित्वम् अजानन्नेव आसम्। इदानीं वेदान्तोपदेशादिना गुरोः आचार्यस्य उपदेशादिना तत्तादृशानाम् अध्यात्मग्रन्थानाम् एतेषाञ्च अनुग्रहेण अहम् अवगतवान्। अतः एतावत्पर्यन्तम् अचेतनतुल्यः एव आसमिति खलु अवगच्छति। अपहतपात्मा सः सर्वभूतान्तरात्मा दिव्यः देवः एकः नारायणः इति सुबालोपनिषत् सः कः इति स्पष्टयति। सर्वत्रापि यस्य यस्य इत्येवं रूपेण उक्त्वा सुबालोपनिषदि सः अन्तर्यामी कः इति चेत् दिव्यः देवः एकः सर्वभूतान्तरात्मा अपहतपात्मा नारायणः इति वक्ति। तत्तादृशश्रुतिशतम् एतादृशम् अर्थतत्त्वम् उपपादयति। अतः एतत्सिद्धान्तदृष्ट्या तु अत्र विरोधो नास्ति। अज्ञब्रह्मविवर्तवादे तु एतादृशः क्लेशः भवति। योनिश्च हि गीयते यद्भूतयोनिं परिपश्यन्ति धीराः कर्तारमीशं पुरुषं ब्रह्मयोनिम् इत्यादिषु धीराः योनिं परिपश्यन्ति भूतस्य योनिं भूतस्य भूतजातस्य प्रपञ्चस्य योनिं कारणं परिपश्यन्ति। कर्तृत्वेन रूपेण पुरुषं ब्रह्मयोनिं पश्यन्ति। ब्रह्मतत्त्वमेव योनिरूपेण अवगच्छन्ति कारणरूपेण अवगच्छन्ति। भूतजातस्य सम्पूर्णस्य प्रपञ्चस्य परमपुरुषमेव परमात्मानं योनित्वेन रूपेण इमाः उपनिषदः सर्वत्रापि स्पष्टरूपेण उद्घोषपुरस्सरम् उपपादयन्ति। अर्थात् योनिश्च हि गीयते हि इति हेतौ योनित्वेन रूपेण कारणत्वेन रूपेण भूतजातस्य प्रपञ्चस्य कारणत्वेन रूपेण इदं परं ब्रह्मतत्त्वं परमपुरुषं परमात्मानम् उपनिषदः गीयते स्पष्टरूपेण उपपादयन्ति। अतः अपि हेतोः इदं परं ब्रह्मैव कारणम्। यस्मात् योनिः नाम उपादानकारणम्। योनित्वम् उपादानकारणत्वं तद्वक्ति अतः उपादानकारणत्वम् अपि अस्ति इत्यर्थः। निमित्तकारणत्वविषये तु भवत्कृतेपि विरोधो नास्ति। अतः निमित्तकारणत्वं तस्मिन्नस्त्येव भवद्दृष्ट्यापि निमित्तकारणत्वमपि अस्ति इति संसाध्य भवत्कृते प्रदर्श्यते। अतः उभयमपि परं ब्रह्मैव उभयम् एकस्मिन् भवति चेदपि विरोधो नास्ति। प्रतिज्ञादृष्टान्त अनुपरोधात् यस्मात् योनिः इति गीयते तस्माच्च उपादानमपि ब्रह्मैव। योनिशब्दश्च उपादानकारणपर्यायः। योनिः इति चेत् उपादानकारणम्। अतः सम्पूर्णस्य प्रपञ्चस्य इदं परं ब्रह्मतत्त्वम् उपादानकारणमपि भवितुमर्हति। अतः परमपुरुषस्य परं ब्रह्मणः पुरुषोत्तमस्य नारायणस्य जगन्निमित्तत्वम् उपादानत्वम् इति उभयमपि अस्मत्सिद्धान्तदृष्ट्या शास्त्रदृष्ट्या वेदान्तोदितदृष्ट्या अविरुद्धमेव सम्भवत्येव। ब्रह्मणः एव निमित्तत्वम् उपादानत्वञ्च इति प्रतिज्ञादृष्टान्तानुपरोधात् अभिध्योपदेशाच्च साक्षाच्चोभयाम्नानादात्मकृतेः परिणामाद्योनिश्च हि गीयते इति
षट्सूत्रात्मकेन अनेन अधिकरणेन उपदिष्टम् इति प्रकृत्यधिकरणम्। अथ अन्तिमम् एकसूत्रात्मकं सर्वव्याख्यानाधिकरणम्। सर्वव्याख्यातम् एतेन सर्वे व्याख्याताः एतेन सर्वेऽपि व्याख्याताः वेदान्तगतानां सर्वेषां जगत्कारणत्व अपेक्षितानां वाक्यानां पूर्णरूपेण ब्रह्मपरत्वेन रूपेण व्याख्यानं कृतमेव। अतः निखिलमपि जगत्कारणवाक्यादिकं ब्रह्मपरमेव। कस्मादारभ्य यतो वा इमानि भूतानि इत्यादि वाक्यादारभ्य इत्यादिषु उदाहृतेषु वाक्येषु जन्माद्यस्य यतः इत्यादिना उक्तं न्यायकलापेन इति चेत् वेदान्तवाक्यार्थं वाक्यसमन्वयार्थम् उक्ताः ये परं सूत्रन्यायाः वर्तन्ते, सूत्ररूपेण विद्यमानाः न्यायाः तेषां कलापेन समुदायेन इत्यर्थः। कलापेन सर्वे वेदान्ताः सर्वाण्यपि उपनिषद्वाक्यानि ब्रह्मपराणि। अतः वेदान्ताः ब्रह्मपराः व्याख्याताः इति द्विरुक्तिः। तदर्थमपि वदति पदाभ्यासः अध्यायपरिसमाप्तिद्योतनार्थः। अनेन एकः अध्यायः परिसमाप्तः, मुख्यः एकः विषयः परिपूर्णः इत्येवं रूपेण उपपादयितुमिव तत् विरुक्तिः इत्यर्थः। व्याख्याताः इति सर्वव्याख्यानाधिकरणम् इति श्रीभगवद्रामानुजविरचिते वेदान्तदीपे प्रथमस्याध्यायस्य चतुर्थः पादः समाप्तश्चायं प्रथमोऽध्यायः। श्रीमते रामानुजाय नमः।